सर्वेभ्यः श्रोतृभ्यः नमो नमः। साप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां स्वागतम्। अहमस्मि कार्यक्रमस्योद्घोषिका ऋचा झा। अस्मिन् कार्यक्रमे वयं भवद्भ्यः सर्वेभ्यः संस्कृतभाषायाः संस्कृतेः च विविधाः पक्षाः प्रस्तुमः। अनेन कार्यक्रमेण भवतां ज्ञानस्य वर्धनं भविष्यति, भवन्तः आनन्दस्य अनुभवं करिष्यन्ति इति आशास्यते। आगच्छन्तु कार्यक्रमस्य प्रारम्भं सुभाषितेन कुर्मः, यच्च प्रस्तौति अस्माकं सहयोगिनी निधिः झा। ये सन्तोष निरन्तर प्रमुदिता तेषां न भिन्नामुदो, ये त्वन्ये धनलुब्ध संकुलधिया तेषां न तृष्णा हता। इत्थं कस्य कृते कृतः सविधिना कीदृक्पदं सम्पदा। स्वात्मन्येव समाप्त हेम महिमा मेरुर्न मे रोचते। समीचीनम्। सम्प्रति सप्ताहस्य प्रमुखाः वार्ताः आदाय उपस्थिता अस्ति सुषमा कुमारी। आगच्छन्तु जानीमः साप्ताहिकी वार्ताः। भारत न्यूजीलैंड देशौ रक्षा शिक्षा खेल वन क्षेत्र सम्बद्धेषु क्षेत्रेषु पंच संधिपत्रेषु हस्ताक्षरितवन्तौ। लोकसभाध्यक्षः ओम बिरला नवदिल्ल्यां विधानसभायाः नवनिर्वाचित विधायकानां कृते समायोजित द्विदिवसीय कार्यक्रमः समुद्घाटितवान्। महाराष्ट्रे नागपुरे हिंसायाः अनन्तरं निषेधाज्ञा तत्र प्रभावीभूतास्ति। अन्ताराष्ट्रिय ओलिम्पिक समिति 28-2000 आयोजयिष्यमाणेषु लॉस एंजेल्स ओलिम्पिक क्रीडासु मुष्टामुष्टि स्पर्धायाः समावेशनम् अभिसंस्तुतम्। सम्यक्। इदानीम् अग्रिमं प्रसङ्गप्रभागं प्रति गच्छामः, यत्र भावपूर्णं स्तवनं विदधाति नरेन्द्रदत्त सेमवालः। प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरम् पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनम् मणिकुण्डलाढ्यम् मन्दस्मितम् मृगमदोज्ज्वलभालदेशम्। अस्तु श्रोतारः, यथा जानीमो वयं यत् ज्ञानमेव परमं बलम्। अतः अग्रिमे ज्ञानविज्ञानप्रभागे अस्माकं ज्ञानस्य संवर्धनाय अद्य अस्माभिः सह उपस्थितो अस्ति अस्माकं सहयोगिन्या निधि तिवारी इत्यनया सह केन्द्रीय संस्कृत विश्वविद्यालये दर्शन विभागे न्यायविशेषज्ञः सहायकाचार्यः यशवन्त कुमार त्रिवेदी महोदयः। प्रिय मित्राणि, आकाशवाण्याः सम्प्रसार्यमाणे संस्कृत साप्ताहिकीति विशिष्टे कार्यक्रमे ज्ञान विज्ञान प्रभागे अद्य प्रत्यक्ष ज्ञान प्रदानाय विराजमानो वर्तते केन्द्रीय संस्कृत विश्वविद्यालये दर्शन विभागे न्याय विशेषज्ञः सहायकाचार्यः यशवन्त कुमार त्रिवेदी महोदयः। अस्तु महोदय, आकाशवाणी पक्षतः अहं निधिः तिवारी भवतः स्वागतं व्याहरामि। नमो नमः। नमो नमः। अहमस्मि यशवन्त कुमारः। इदानीं केन्द्रीय संस्कृत विश्वविद्यालयस्य मुख्यालये कार्यरतोऽस्मि।
महोदय, एवं ज्ञायते यत् एतादृशी अवधारणा वर्तते समाजे यत् न्यायशास्त्रं क्लिष्टमिति, अपि च सामान्यजनाः अवगन्तुमपि न शक्नुवन्ति। तर्हि कथम् अद्यत्वे न्यायशास्त्रं प्रासङ्गिकं वर्तते इति कृपया प्रख्यापयतु। अतीव महत्वपूर्णस्य प्रश्नस्य उत्तरं भूमिकाम् उक्त्वा वदिष्यामि। वस्तुतः भारतीय ज्ञान परम्परायाः सर्वविधानामपि ज्ञानशाखानां प्रारम्भिकानि स्रोतांसि बिन्दुरूपेण वेदे एव स्थापितानि सन्ति। भारतीय चिन्तन परम्परायाः शीर्षस्थानं ज्ञानराशिः वेदः भवति। एतस्यैव वेदस्य अर्थावबोधनार्थं वेदाङ्गादीनि निरूपितानि सन्ति, अथ च 18 विद्यास्थानानि अपि सन्ति। तथापि दुःखमयं संसारं दृष्ट्वा संसारात् निवृत्तिः कथं भवति, जन्ममरणाभ्यां निवृत्तिः कथं भवति, मुक्तिः कथं भवति, एतत् सर्वं विचिन्त्य अस्माकं महर्षिभिः ज्ञानकाण्डम् आश्रित्य दर्शनशास्त्राणां रचना कृता वर्तते। दर्शनशास्त्रस्य यौगिक व्युत्पत्तिः भवति। दृश्यते अनेन इति दर्शनम्। अत्र करणार्थक लिट् प्रत्ययेन अयं शब्दः निष्पन्नः भवति, अर्थात् ज्ञानस्य यत् करणं भवति तदेव दर्शनम् इति उच्यते। वस्तुतः महर्षिभिः विरचितं मोक्षपरकं शास्त्रं दर्शनशब्देन व्यवह्रियते। तेषु शास्त्रेषु अयं शब्दः दर्शनशब्दः रूढः विद्यते। तेषु दर्शनशास्त्रेषु न्यायदर्शनमपि अन्यतमं दर्शनं विद्यते। दर्शनशास्त्रस्यास्य प्राचीननव्यभेदेन 2 धारा प्रचलिता विद्यते। तासु एका धारा प्राचीनपरम्परा, सा धारा सूत्रपरम्पराम् आश्रित्य भाष्य, वार्तिक, टीका, परिशुद्धि, व्याख्या ग्रन्थेन विकसिता विद्यते। अस्याः परम्परायाः आधारः ग्रन्थः भाष्य, वार्तिक, तात्पर्य, टीका, परिशुद्ध्यादयः सन्ति। अस्याः परम्परायाः ग्रन्थाः येऽपि प्रणीताः सन्ति तत्र शब्दाः सरलाः सन्ति, किन्तु तेषाम् अर्थगाम्भीर्यं भवति। भावगम्भीराः शब्दाः तत्र प्रतिपादिताः सन्ति। अर्थस्य गाम्भीर्यम् अधिकं विद्यते। द्वितीया धारा भवति नव्यन्यायस्य धारा। अस्याः धारायाः प्रादुर्भावः गङ्गेशोपाध्यायस्य तत्त्वचिन्तामणिग्रन्थस्य लेखनेन सञ्जातः। वस्तुतः इयं परम्परा प्रमाणम् आश्रित्यैव लिखिता वर्तते। अस्याः परम्परायाः ये ग्रन्थाः सन्ति ते प्रमाणम् आश्रित्यैव लिखिताः सन्ति। न्यायशास्त्रस्य यत् प्रारम्भिकशब्दानां श्रवणं कृत्वा तस्य काठिन्यस्य अनुमानम् अस्माभिः क्रियते यत् इदं शास्त्रं बहु कठिनमस्ति, अत्र विलक्षणशब्दानां प्रयोगः भवति। किन्तु यदा एतेषां तत्तत् परिगणितशब्दानाम् अर्थपरिज्ञानं कृत्वा तस्य कुत्र प्रयोगः भवति एतत् सर्वं ज्ञात्वा यदि न्यायशास्त्रस्य अन्ते प्रविशामः, अर्थात् एतेषां ग्रन्थानाम् अध्ययनं कुर्मः, तदा तु काठिन्यमपि अपगच्छति। तदा किं नाम काठिन्यं? काठिन्यं तु नास्त्येव, अत्र बहु सारल्यम् अस्ति। समीचीनं प्रतिपादितं भवता। अस्तु महोदय, अहं ज्ञातुम् इच्छामि यत् साम्प्रतिके काले मोक्षप्राप्तये साधनत्वेन दर्शनस्यास्य अथवा न्यायशास्त्रस्य उपादेयता का विद्यते इति। कृपया स्वविचारान् प्रकटयतु। भवत्याः अयं प्रश्नः बहु सम्यक् वर्तते। वस्तुतः भारतीयदर्शनं स्वसिद्धान्तान् श्रुत्यनुसारेणैव प्रामाण्यम् उररीक्रियते। अस्य प्रामाण्यं कथं भवति? प्रामाण्यं तर्केण आगच्छति। अयं तर्कः भारतीयदर्शनेन स्थापितश्च भवति। तेन धर्मस्य स्थापनायां निर्णये च दर्शनस्य स्थानम् अन्यतमं भवति। दर्शनस्य यत् सिद्धान्तः वर्तते तत्र तर्कस्य प्रतिष्ठा भवति। यथा मनुनापि उक्तम्, आर्षं धर्मोपदेशंश्च वेदशास्त्राविरोधिना यस्तर्केणानुसन्धत्ते स धर्मं वेदनेतरः। अर्थात् वेदशास्त्राविरोधिना तर्केण यदनुसन्धीयते तदेव धर्मः। तर्कः भारतीयदर्शनस्य अङ्गं भवति। भारतीयदर्शनम् अर्थात् भारतदेशे समुत्पन्नानां तार्किकानां विचाराणां संज्ञामात्रम्। पाश्चात्यदर्शनमस्ति तत् ऐहिकानां दुःखानां निवारणे, मनोविनोदे, बुद्धिविलासे, विजृम्भणमात्रे वा पर्यवस्यति। किन्तु भारतीयदर्शनं केवलं विजृम्भणं नास्ति, किन्तु व्यवहारिकं मुक्तिपर्यन्तं लक्ष्यम् उररीकृत्य प्रवर्तते। वस्तुतः भारतीयपरम्परायां धर्मदर्शनयोः सम्बन्धः अतीव प्रगाढः विद्यते।
भारतीय ज्ञान परंपरायाः सर्वोत्कर्षावस्थां प्रति आनयने भारतीय जीवन पद्धतौ अनुस्यूतस्य भारतीय दर्शनेन परिपुष्टस्य विचारस्य महत्वपूर्णा भूमिका दृश्यते। समाजे धर्मे नित्यकार्ये च दर्शनशास्त्रस्य अनुस्यूतता क्षीरे शर्करावत् भवति, क्षीरे जलमिव भवति। भगवता मनुनापि कथितं सम्यक् दर्शन संपन्नः जनः कर्मणि न लिप्यते, दर्शने यस्य गतिर्नास्ति सः संसारं भजते। भारतीय जनानां जीवन पद्धतौ दर्शन धर्मयोः अनुस्यूतता विद्यते। दर्शनं भारत समाजे मनोविनोदस्य बुद्धिविनोदनस्य साधनं नास्ति, किन्तु समाजस्य प्रतिव्यक्तेः जीवनचर्यायाम् आचारपद्धतौ च अस्य अनुस्यूतता दृश्यते। भारतीय समाजे दर्शनशास्त्रम् अतीव लोकप्रियं। साधारणजनस्यापि मनसि विश्वासः भवति यत् जगन्मिथ्या ब्रह्मैव सत्यम्। उक्तं च वर्तते ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। अस्याः पङ्क्तेः प्रचारप्रसारः समाजस्य प्रत्येक व्यक्तौ विद्यते। अतः एतादृशानां वाक्यानां प्रसिद्धिं दृष्ट्वा ज्ञातुं शक्यते यत् भारतीयदर्शनं तत्सिद्धान्तश्च भारतीयजनमानसे सततरूपेण प्रवाहमानः वर्तते। भारतस्य प्रत्येकम् आस्तिकजनः विश्वसिति यत् आत्मनः स्वरूपं नित्यम्, अयमेव कृतसञ्चितानां कर्मणां फलभोक्ता वर्तते। एतादृशानां भारतीयदर्शनसम्बन्धितानां वाक्यानां प्रचारप्रसारः जने जने अनुभूयते। सुष्ठुक्तं भवता महोदय, काणादं पाणिनीयं च लोकोपकारकम् उच्येते किल, तर्हि कथमिदं न्यायशास्त्रं लोकोपकारकं सिद्धं भवतीति कृपया एतस्मिन् विषये स्वविचारं प्रकटयतु भवान्। अतीव सम्यक् अयं प्रश्नः वर्तते। काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इयं पङ्क्तिः अतीव प्रसिद्धा विद्यते। ध्वन्यालोककारेणापि उक्तं यत् प्रथमो हि विद्वांसः वैयाकरणाः वस्तुतः सर्वशास्त्रस्य शब्दाश्रयणेनैव निरूपणं भवति। शब्दस्य आश्रयणं विना तेषां निरूपणं भवत्येव नहि। तद्वदेव न्यायशास्त्रस्य तर्कप्राधान्यात् शास्त्राणां निरूपणं तर्कस्य आश्रयणेनैव परिनिष्ठिततया भवितुम् अर्हति। तर्काश्रयणं विना तेषां निरूपणं सम्यक् भवितुं नार्हति। तेषां निरूपणं तु भवति, किन्तु विदुषां तत्र रुचिः नोत्पद्यते। यथा मल्लिनाथेन उक्तं, नामूलं लिख्यते किञ्चित् नानपेक्षितम् उच्यते। अमूलं किमपि न लिख्यते, अथ च अनपेक्षितमपि न उच्यते। वस्तुतः मूलामूलयोः निर्धारणं तर्केनैव भवति। यत् किं मूलं किम् अमूलं, कस्य अत्र लेखनं कस्य अत्र लेखनं न कुर्मः, अस्य विवेचनं बुद्ध्या तर्कयुक्त्या च क्रियते। एवमेव अपेक्षितानपेक्षितस्य च निर्धारणमपि तर्केण क्रियते। यत् अत्र किम् अपेक्षितं किम् अनपेक्षितम्, अस्मिन्नेव प्रसङ्गे संगतेः निरूपणं कृतमस्ति। अर्थात् एकस्य पदार्थस्य निरूपणानन्तरं कस्य निरूपणं क्रियते, तदर्थं संगतेः व्यवस्था परिकल्पिता वर्तते। अर्थात् संगतिम् आश्रित्यैव एकस्य पदार्थस्य निरूपणानन्तरं द्वितीयस्य पदार्थस्य निरूपणं भवति। एवं प्रकारेण कणादशास्त्रस्य अर्थात् न्यायवैशेषिकशास्त्रस्य च उपयोगिता सर्वस्मिन् शास्त्रे विद्यते। अतः एतेषाम् अध्ययनेन समेषां शास्त्राणाम् अवगमनसामर्थ्यं तत्र प्रवेशः भवति। इत्थं न्यायशास्त्रस्य उपयोगिता इदानीमपि विद्यते। अत्रैव विरमामि। सम्प्रति अस्तु महोदय, अस्मै साक्षात्काराय भवान् स्वकालः प्रदत्तवान्। निश्चयेन अनेन संवादेन श्रोतारः अस्माकं लाभान्विताः भविष्यन्ति इति मनसि निध्याय भवन्तं प्रति हृदयतलात् धन्यवादान् आविष्करोमि, ज्ञापयामि च। नमो नमः। अस्तु, धन्यवादाः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः। निश्चयमेव आसीत् ज्ञानवर्धकः अयं संवादः। अयि प्रियाः श्रोतारः, अधुना क्रमो वर्तते संस्कृतदिग्दर्शनस्य। अतः अस्मिन् प्रभागे अस्माकं सहयोगी पुरुषोत्तम शर्मा संस्कृतस्य प्रवर्धनाय जगति अनुष्ठिताः संस्कृतभाषायाः तत्सम्बन्धितानां च वार्ताः प्रस्तौति।
केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरे प्राध्यापक विकास केन्द्रेण 6 दिवसीयः संस्कृत प्रौद्योगिकी प्रशिक्षणात्मकः अल्पावधि कार्यक्रमः आयोजयिष्यते। अयं कार्यक्रमः मार्च मासस्य 20 दिने आरप्स्यते। बिहारस्य मोतिहारी स्थिते महात्मा गान्धी केन्द्रीय विश्वविद्यालये 2 दिवसीया अन्ताराष्ट्रिया संगोष्ठी समायोजिता। मार्च मासस्य 6-7 च दिने आयोजितायां संगोष्ठ्यां भारतीय ज्ञान परम्परा आर्यभाषाः चेति विषये विमर्शो जातः। नवदिल्लीस्थे श्रीलाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये पूर्वछात्र परिषदः पञ्जीकरणम् अभवत्। इदानीं विश्वविद्यालयस्य प्राक्तन छात्राः पूर्वछात्र परिषदि आत्मानं पञ्जीकर्तुं शक्नुवन्ति। अयि श्रोतृवृन्दाः, चलामस्तावत् बालश्रोतृभ्यः समर्पिते अग्रिमे बालवल्लरी प्रभागे। यथा जानीमो वयं यत् ह्यः बिहार दिवसः आसीत्, अतः सर्वेभ्यः शुभकामनाः। अस्मिन् अवसरे आगच्छन्तु, शृण्मः नालन्दा विश्वविद्यालयस्य परिचय सम्बद्धा एका कथा, या प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा। बालाः विकसितभारतस्य कल्पनाकाले बिहारदिवसस्य च अवसरे श्रोष्यामः एकां कथां, न केवलं भारतस्य अपितु जगतः शिक्षाकेन्द्रस्य विषये या आधारिता। बहुवर्षपूर्वं 7म शतके एकः बालकः नालन्दा विश्वविद्यालये शिक्षां प्राप्तुं गन्तुम् इच्छति स्म। बालकः विश्वविद्यालयस्य द्वारे प्रवेशपरीक्षा इति लेखं दृष्ट्वा चिन्तितः अभवत्। सः प्रवेशाय आचार्यस्य समीपं गतवान्। बालकः पृच्छति, गुरो, अहं शिक्षां प्राप्तुम् इच्छामि, किं मम प्रवेशः सम्भवः? गुरुः वदति, अत्र प्रवेशः केवलं तस्मै यस्य ज्ञानाय जिज्ञासा भवति। गुरुः तस्मै एकं प्रश्नं पृष्टवान्, त्वं किमर्थं ज्ञानमिच्छसि? बालकः उत्तरं दत्तवान्, ज्ञानं प्रकाशः अस्ति, अज्ञानं तमः। अहं प्रकाशे गन्तुम् इच्छामि। गुरुः प्रसन्नः अभवत्। सः तस्मै विश्वविद्यालये प्रवेशं दत्तवान्। नालन्दा अर्थात् ज्ञानं ददाति, विद्यायाः दीपः। नालन्दा केवलं विश्वविद्यालयः न, अपितु भारतीय विद्यायाः गौरवः आसीत्। बालः, शिक्षास्ति ज्ञानाय सदा जिज्ञासा स्यात्। समीचीना एषा कथा। प्रियाः सहृदयाः श्रोतारः, इदानीम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र अस्माकं सहयोगी दीपक सोलंकी श्रावयति संस्कृत, हिंदी, गुजराती, बांग्ला, तेलुगु, पंजाबी भाषासु कानिचन वाक्यानि। सरलता सबसे मूल्यवान आभूषण है। हिंदी। सारल्यम ही आभरणम सर्वतो मूल्यवत। संस्कृत। સરળતા એ સૌથી કિંમતી આભૂષણ છે। ગુજરાતી। સરળતા હલો સબચેয়ে મૂલ્યવાન અલંકાર। બાંગ્લા। સરળતા અત્યંત વિલુવૈન આભરણમ। તેલુગુ। સરળતા સબ તો कीमती गहना हुंदा है। पंजाबी। संयम ही जीवन को स्वास्थ्य, सफलता और सार्थकता प्रदान करता है। हिंदी। जीवनाय स्वास्थ्यं साफल्यं सार्थक्यं च प्रददाति संयमः। संस्कृत। संयम जीवनने आरोग्य, सफलता અને સાર્થકતા આપે છે। ગુજરાતી। સંયમ ઈ જીવન કે સ્વાસ્થ્ય, સાફલ્ય એવં સાર્થકતા પ્રદાન કરે। બાંગ્લા। સંયમનમ માત્રમે జీవితానికి ఆరోగ్యాన్ని, విజయాన్ని మరియు అర్థాన్ని అందిస్తుంది। తెలుగు। સંયમી જીવનનું હૃષ્ટપુષ્ટ, સફળતા અને સાર્થકતા દેંદા है। पंजाबी। अहो सम्यक् भवते साधुवादाः। अयि श्रोतृजनाः, अधुना आगतो अस्ति समयः प्रस्थानवेलायाः, किन्तु अग्रिमे सप्ताहे अस्मिन्नेव काले एकम् अभिनवम् अङ्कमादाय पुनः उपस्थास्यामहे। किन्तु स्मर्यताम् यत् भवतां सहभागित्वं समर्थनमेव अस्मान् प्रेरयति। अतः भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियां च अवश्यमेव प्रेषयन्तु। अस्माकम् ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। गमनात् प्राक् प्रार्थयामि यत् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः इति। ओम् नमो नमः।
नमस्कार।